वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यम् तं तोटकं वार्तिककारमन्यान्नस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ आप्यायन्तु ममाङ्गानि ॐ आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् सर्वं ब्रह्मोपनिषदम् माहं ब्रह्म निराकुर्याम् अहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत् ब्रह्म निराकरोत् अनिराकरणमस्त्वनिराकरणं मे अस्तु। निराकरणं मे अस्तु।
तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। तदात्मनि निरतेय उपनिषत्सु धर्मास्ते धर्मास्ते मयि मयि सन्तु सन्तु ते ते मयि मयि सन्तु। सन्तु। ॐ शान्तिः शान्तिः शान्तिः। ॐ शान्ति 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 शान्तिः। अद्य केनोपनिषत् सारं पश्यामः। भाष्यसहितम् उपनिषद् दृष्टवन्तः। उपनिषत् सारं प्रत्येकं खण्डस्य सारं पश्यामः। अस्याः उपनिषदः शान्तिपाठः आप्यायन्तु ममाङ्गानि इति आरभ्यते। शान्तिपाठस्य अर्थः कः इति चेत् वाक् प्राणश्चक्षुः। मम वाक् प्राणः चक्षुः श्रोत्रं बलम् इन्द्रियाणि अतो सर्वाणि च अङ्गानि आप्यायन्तु। मम अङ्गानि सर्वाणि इन्द्रियाणि आप्यायन्तु। किमर्थं? ब्रह्मज्ञानप्राप्तये वृद्धिं प्राप्नुवन्तु, अनुकूलत्वेन वृद्धिं प्राप्नुवन्तु। ब्रह्म उपनिषद वेद्यम्, अतः एव उच्यते औपनिषदं ब्रह्म। सर्वं ब्रह्म उपनिषदं। तद्ब्रह्म सर्वं पूर्णं भवति। अतः तद्ब्रह्म मा निराकुर्याम्, मा तिरस्कुर्याम्। ब्रह्म मां मा निराकरोत्, ब्रह्म मा निराकरोत् इति चेत् संसारे ब्रह्म न पातयतु, वियोजयतु इत्यर्थः। मे निराकरणमस्तु, मम निराकरणमस्तु। उपनिषत्सु ये धर्माः उक्ताः ते सर्वे आत्मनि निरते। ये धर्माः उक्ताः सद्धर्माः क्षमादयाः, ते धर्माः मयि सर्वदा सन्तु, मयि सन्तु इति शान्तिपाठः। उपनिषत्सु ये धर्माः उक्ताः ते सर्वे मयि भवतु, सन्तु इति प्रार्थना। यथा गीतायाम् उक्ताः अमानित्वम् मदम्बित्वम् इति धर्माः, ते सर्वे धर्माः ज्ञानकूलाः, ज्ञान अनुकूलाः भवन्ति। अतः ते सर्वे मयि सर्वदा भवन्तु, मयि सन्तु इति प्रार्थना। इत्युक्ते अहं साधनचतुष्टय सम्पन्नः भवामि इति प्रार्थना। एव प्रार्थना शान्तिपाठद्वारा सर्वैः क्रियते, सर्वैः विद्यार्थिभिः क्रियते। एषा उपनिषद् केनोपनिषद् इति नाम्ना ज्ञायते। सामवेदीय उपनिषद केनोपनिषद। सामवेदीया तलवकार उपनिषद एषा उपनिषद तलवकार शाखायां वर्तते। सामवेदे एव छान्दोग्य उपनिषद अपि वर्तते। सामवेदे तलवकार शाखायां एषा उपनिषद वर्तते। सा उपनिषद एका महत्वपूर्णा उपनिषद। किमर्थम् इति चेत् अस्याम् उपनिषदि एव केचित् मुख्यमन्त्राः वर्तन्ते।
प्रतिबोधविदितं मतं श्रोत्रस्य श्रोत्रम् इत्यादि मन्त्राः वर्तन्ते। अस्याः उपनिषदः प्रथममन्त्रः केनेषितम् इति आरभ्यते। अतः एव अस्याः उपनिषदः नाम केनोपनिषद् इति। अस्याम् उपनिषदि 4 अध्यायाः सन्ति। प्रथम अध्याये 9 मन्त्राः सन्ति। द्वितीय अध्याये 5 मन्त्राः, तृतीय अध्याये 12 मन्त्राः, चतुर्थ अध्याये 9 मन्त्राः सन्ति। आहत्य 25 मन्त्राः सन्ति। प्रथम अध्याये नवम, अत्र 8 इति दृश्यते, किन्तु 9 मन्त्राः वर्तन्ते इति वक्तुं शक्यते। किमर्थम् इति चेत् तृतीय मन्त्रः कस्मिन् ग्रन्थे पुस्तके तृतीय मन्त्रः द्विधा विभज्य दत्तः। अतः 9 मन्त्राः सन्ति प्रथम अध्याये। प्रथम अध्याय द्वये आत्मविद्या विद्यते। इत्युक्ते अध्यायद्वयस्य विषयः आत्मविद्या। तृतीय अध्याये आख्यायिका वर्तते। ब्रह्मः देवेभ्यो विजिज्ञे इति तृतीय अध्यायः आरभ्यते। तत्र एका आख्यायिका वर्तते। चतुर्थ अध्याये आत्मविद्या योग्यता प्राप्तये कानिचित् साधनानि वर्तन्ते। अतः अस्याम् उपनिषदि 4 अध्यायाः सन्ति, 25 मन्त्राः सन्ति। यथा अन्यासु उपनिषत्सु वर्तन्ते तथा अत्रापि ब्रह्मविद्यायाः उपदेशः, ब्रह्मविद्यायाः प्रकटीकरणं गुरुशिष्यसंवादरूपेण वर्तते। अस्माभिः दृष्टं कठोपनिषदि गुरुः यमधर्मराजः, शिष्यः नचिकेताः। मुण्डक उपनिषदि कः गुरुः, अंगिराः गुरुः, शिष्यः तु शौनकः। किन्तु अस्याम् उपनिषदि गुरोः नाम वा शिष्यस्य नाम वा उक्तं नास्ति, किन्तु गुरुः वर्तते, शिष्यः अपि वर्तते एव। किमर्थम् इति चेत् उपनिषत्सु विद्या उपदेशः गुरुशिष्यसंवादरूपेण एव वर्तते। किमर्थम् इति चेत् ब्रह्मात्मतत्त्वस्य अति सूक्ष्मवत्वं वर्तते इति कारणात् संवादरूपेण विद्यायाः उपदेशः वर्तते। ब्रह्मतत्त्व अवगमन सौकर्यार्थमेव ब्रह्मोपदेशः संवादरूपेण, गुरुशिष्य संवादरूपेण सर्वासु उपनिषत्सु वर्तते। अस्याम् उपनिषदि प्रथम मन्त्रः शिष्यस्य प्रश्नरूपेण वर्तते। उपनिषदः आरम्भः शिष्यस्य प्रश्नरूपेण वर्तते। प्रथम अध्यायस्य प्रथम खण्डे जिज्ञासा वर्तते। जिज्ञासा, ब्रह्मजिज्ञासा। अत्र शिष्यस्य प्रश्नः, शिष्यः कश्चित् साधनचतुष्टय सम्पन्नः अधिकारी। सः शिष्यः समित्पाणिः सन् यथाविहितं गुरुम् उपसद्य
पृष्टवान् तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया इति गीतायां उक्तद्वारा नमस्कृत्य गुरुं प्रति गत्वा हे गुरो मम नमस्कारः स्वीक्रियताम् मम प्रश्नस्य उत्तरं कृपया दीयताम् इति उक्तवान्। गुरुः अपि प्रसन्नः भूत्वा प्रश्नं श्रावयितुम् अनुमतिं दत्तवान्। अनन्तरं शिष्यः पृच्छति। शिष्यस्य प्रश्नः एव प्रथममन्त्रः। शिष्यः पृच्छति केनेषितं पतति प्रेषितं मनः इति। केन प्रेरिता वाक् वदति चक्षुः श्रोत्रं च कः देवः युनक्ति। केनेषितं पतति प्रेषितं मनः केन प्राणः प्रथम प्रीतियुक्तः। केनेषिताम् इमां वाचां इमां केनेषितां वाचम् इमां वदन्ति चक्षुश्रोत्रं कौ देवो युनक्ति। कः देवः युनक्ति चक्षुः श्रोत्रं च। केन प्रेरितं मनः स्वविषयेषु पतति गच्छति। केनेषितं प्रेषितं पतति मनः विषयं प्रति गच्छति। इन्द्रियाणि केन प्रेरितुः शक्त्या स्वकार्यं कुर्वन्ति। अतः प्रेरक जिज्ञासा तदेव प्रथमखण्डस्य विषयः। कः प्रेरकः सः चेतनः वा अचेतनः वा। केन इषितं सन्निधिमात्रेण प्रेरितम् एतत् मनः मनः संकल्प विकल्पात्मकं मनः स्वविषयं प्रति गच्छति। अस्माकं मनः तु सर्वत्र सर्वेषु विषयेषु धावति। तत् कथं केन इषितम् अस्ति कस्य संकल्पेन मनः स्वकीयं कार्यं करोति। मनः तु जडम्। अतः प्रेरकं विना स्वयमेव कर्तुं न शक्यते मनसा। अतः कः प्रेरकः कः प्रेरकः चेतनः वा अचेतनः। अचेतनः न भवितुम् अर्हति न शक्यते। किमर्थं चेतनः मनः तु जडम्। मनः स्वविषयेषु स्वविषयं प्रति धावति स्वविषयेषु धावति। अतः कश्चन चेतनः अवश्यं भवेत् इति ज्ञातुं शक्यते। तदेव शिष्यस्य प्रश्नः कः इति। प्राणः मुख्यप्राणः मनसः प्राणाधीनत्वम् अस्ति। इन्द्रियाणामपि सर्वेन्द्रियाणामपि प्राणाधीनत्वम् अस्ति। अतः प्राणः प्रथमः मुख्यः इति प्रधानः इति उक्तः अस्ति। प्राणः अस्मिन् शरीरे प्रथमः। प्राणं विना इन्द्रियाणि विषयं प्रति इन्द्रियविषयः ये विषयाः भाग्यविषयाः सन्ति तान् प्रति इन्द्रियाणि गच्छन्ति। तद् न भवति। कथं भवति न भवति। मनसः प्राणाधीनत्वम् अस्ति। अतः प्राणं विना मनः अपि स्वकार्येषु स्वकार्यं कर्तुं न शक्नोति। इन्द्रियाणि अपि न शक्नुवन्ति। अतः प्राणः मुख्यप्राणः प्रथमः इति। अत्र प्रश्नः भवति केन युक्तः प्राणः केन युक्तः प्राणः अस्ति केन नियोजितः प्राणः चलति इति प्रश्नः। कस्य आज्ञया प्राणः चलति शरीरस्य रक्षणं करोति इति। केन प्रयुक्तः प्राणः प्रेरितं सत् अस्माकं शरीरे ऊर्ध्वदेशं वा अधोदेशं वा कथं गच्छति। केन प्रेरितं सत् गच्छति। वयं वाचं वदामः। यां वाचं वदामः तस्याः प्रेरणा कुतः आगच्छति। वागीन्द्रियं केन सञ्चालितं सत् शब्द उच्चारणं करोति। तालादिषु स्थानेषु उत्पद्यमानानां वाचां प्रेरकः कः प्रेरकः
केन प्रेरिता वाचः केन प्रेरिता वाक् तालु आदिषु स्थानेषु वाक् वाचः उत्पन्नः भवति इति शिष्यस्य प्रश्नः। कः सः देवः? श्रोत्रं चक्षुश्रोत्रं कः देवः युनक्ति? कः सः देवः यः चक्षुषी या शक्तिः वर्तते दर्शनशक्तिः, तद्वत् श्रोत्रे या शक्तिः वर्तते श्रवणशक्तिः, कः युनक्ति स्वविषयेषु नियोजयति, कः कः सः देवः? एतदेव शिष्यस्य बुद्धिपूर्वक प्रश्नः। प्रश्नेन शिष्यस्य प्रश्नेन ज्ञातुं शक्यते शिष्यः विवेकी इति, विवेकवान्। शिष्यः जडचेतन विवेकी इति ज्ञातुं शक्यते। शिष्यः जानाति यत् मनः प्राणः इन्द्रियाणि सर्वाणि जडानि इति। अतः जड पदार्थैः जड विषयैः स्वयमेव किंचित् कर्तुं न शक्यते। यथा रथः वर्तते, रथयन्त्रं वर्तते, रथयन्त्रं स्वयं न चलति, कश्चन सारथिः वर्तते अपेक्षते। तथा एव अस्मिन् शरीरे अपि कश्चन सारथिः वर्तते एव। सः एव प्रेरकः, कः सः इति शिष्यस्य प्रश्नः। शिष्यस्य प्रश्नं श्रुत्वा गुरुः द्वितीय मंत्रतः उत्तरं ददाति। श्रोत्रस्य श्रोत्रं, मनसो मनः, यद्वाचोः वाचं समुप्राणस्य प्राणः इति। एषः मन्त्रः अति मुख्य मन्त्रः। यः श्रोत्रस्यापि श्रोत्रं, मनसः अपि मनः, वाचः अपि वाक् अस्ति, सः एव परब्रह्म। इन्द्रियाणि स्वयं जडानि, तानि इन्द्रियाणि ब्रह्मणः चैतन्यशक्त्या एव कार्यं कुर्वन्ति। इन्द्रियाणां प्रेरकः कश्चन अन्यः देवः न, अपि तु आत्मा एव। सः इन्द्रियाणां शक्तिप्रदायकः। कर्णः स्वयं न शृणोति। कर्णस्य अन्तः या शक्तिः वर्तते श्रवणशक्तिः, सा शक्तिः आत्मनः एव। अतः आत्मा एव श्रोत्रस्य श्रोत्रं, मनसो मनः। मनः स्वयमेव चिन्तनं कर्तुं न शक्नोति जडत्वात्। मनसि या चेतना स्फुरति सा तु आत्मनः एव। तद्वतेव वाचोः वाक्, या शक्त्या भाषते सा शक्तिः तस्य आत्मनः एव। प्राणस्य प्राणः, तद्वत् प्राणः तु जडः एव। आत्मनः मात्रेण एव शरीरं जीवति। नो चेत् शरीरं पतति एव। तद्वत् चक्षुषः चक्षुः, नेत्रे तु केवलं, नेत्रे गोलके स्तः। नेत्रे गोलकाभ्यां द्रष्टुं न शक्यते। या शक्तिः वर्तते नेत्रेषु नेत्रे, सा शक्तिः तया एव द्रष्टुं शक्यते। सा शक्तिः तु आत्मनः एव। येन चक्षुः ईशते, यथा पंचदश्याम् अस्माभिः दृष्टं, पंचकोश पंच महावाक्य प्रकरणे प्रथम श्लोकः। येन चक्षुः ईक्षते, कर्णेन्द्रियं शृणोति, नासिका जिघ्रति, वाक् व्याकरोति, स्वादु अस्वादु
रसो जानाति सह आत्मा इति। सह आत्मा सह एव देवः सह एव युनक्ति सह प्रेरकः। अतः श्रोत्रस्य श्रोत्रं तच्छ्रोत्रं मनसः मनः तद्मनः वाचोः वाक् सा वाक् प्राणस्य प्राणः सः प्राणः चक्षुषः चक्षुः तच्चक्षुः आत्मा एव। अतः आत्म आत्मज्ञानम् आत्मज्ञानेन अतः आत्मज्ञानम् आवश्यकम्। आत्मज्ञानेन किं फलं तदपि उक्तं मंत्रे अस्मिन् मंत्रे। अतः एषः मन्त्रः पूर्णतया वर्तते। फलश्रुतिः अपि उक्तः अस्ति। अतिमुच्य धीराः अतिमुच्य धीराः विवेकिनः विवेकिनः पुरुषाः अहं भावं त्यक्त्वा अहं श्रोता अहं द्रष्टा इति अभिमानं त्यक्त्वा अहम् आत्मा इति धीराः जानन्ति। धीराः विवेकिनः आत्मानात्म विवेकिनः ब्रह्मविदः इति अर्थः। अतः ते अतिशयेन आत्मानं पृथक् कृत्वा अनात्मनः मनादिभिः संबंध असंबंधं ज्ञात्वा अस्मात् लोकात् प्रेत्य प्रेत्य अस्मात् लोकात् अमृताः भवन्ति। अस्मात् मर्त्यलोकात् देह अभिमानात् इत्यर्थः। मर्त्यलोकात् देह अभिमानात् गत्वा उपरि गत्वा अमृताः भवन्ति। जन्म मरण बन्धनात् मुक्ताः भवन्ति अमृतत्वम् आप्नुवन्ति अमृतत्वम् आप्नुवन्ति। अतः धीराः धीराः इति शब्दः विशेष शब्दः। केवलं बुद्धिमान् न अपितु यः धियं बुद्धिं प्रेरयति तम् आत्मानं यः पश्यति सः एव धीरः। अतः धीराः इति यः आत्मानं इन्द्रियादिभ्यः इन्द्रिय मन आदिभ्यः पृथक् पश्यति सः एव संसार बन्धनात् मुक्तः भवति इति द्वितीय मंत्रः। तृतीय मंत्रतः विचारः आरभ्यते। आत्मविचारः आरभ्यते। कुतः मन आदिभिः आत्मा न गृह्यते इति पृच्छेत्। न तत्र चक्षुर्गच्छति। चक्षुः रूपग्राहकः वर्णग्राहकः। चक्षुषा वर्णग्रहणं भवति रूपग्रहणं भवति। ब्रह्मणः तु रूपादिहीनत्वात् चक्षुरिन्द्रियं तत्र ब्रह्मणि न गच्छति न प्राप्नोति। अतः न तत्र चक्षुर्गच्छति न वाग् गच्छति। शब्दस्यापि जनकत्वात् जनन कारणत्वात् ब्रह्मणः वाक् अपि तत्र ब्रह्मणि न गच्छति। नो मनो न विद्मः। मनः मनः तु संकल्प विकल्पात्मकं मनः। मनः तु अन्यस्य विषयस्य संकल्पयितुर् भवति विकल्पयितुर् भवति न तु आत्मनः। अतः मनः अपि न तत्र गच्छति ब्रह्मणि न गच्छति। अतः नो मनः इति न विद्मः न विजानीमः। अतः ब्रह्म अगोचरत्वात् ईदृशमेव ब्रह्म वर्तते इति वयं न जानीमः। यथैतदनुशिष्यात् येन प्रकारेण ब्रह्मविषयं प्रति ब्रह्मविषयं ब्रह्म ब्रह्म शिष्यं प्रति अनुशिष्यात् इति अपि वयं न जानीमः। शास्त्रं विना पूर्वाचार्य यथा उक्तं तद्विना शास्त्रैः विना अनुशासनम् उपदेशः उपदिष्टुं वयं न जानीमः इति अर्थः। अतः तद्ब्रह्म विदितात् विदितात् अतो अविदितात् हदि। अतः तद्ब्रह्म विदितात् विदितात् इत्युक्ते ज्ञान विषयात् ज्ञेय विषयात् अन्यत् पृथक् इत्यर्थः। ब्रह्म तत् ब्रह्म पृथक् न तो केवलं विदितात् अविदितादपि
ज्ञान अविषयादपि अव्याकृतादपि मनः पृथक् एव विदिताद् अथो अविदितादधि पृथक् एव यद्वाचा न अभ्युदितं येन वाक् अभ्युद्यते अतः तद्ब्रह्म वाचा न अभ्युदितं भवति अभ्युदितम् इत्युक्ते अप्रकाशितं भवति न प्रकाशितं न अभ्युदितम् अप्रकाशितं प्रकाशितं न भवति येन चैतन्येन आत्मचैतन्येन वाक् प्रकाश्यते वाचा न अभ्युदितं येन वाक् अभ्युद्यते वागीन्द्रियेण ब्रह्म वागीन्द्रियेण न अभ्युदितम् अप्रकाशितं किन्तु येन आत्मचैतन्येन वाक् अभ्युदितं भवति प्रकाशितं भवति यन्मनसा न मनुते येन आगुः मनः मतं तद्ब्रह्म मनसा मनसा न जानाति पुरुषः न जानाति येन आत्मज्योतिषा मनः मतं भवति विज्ञातं भवति यन्मनसा न मनुते येन येन आत्मज्योतिषा येन इति पदस्य अर्थः भाष्यकारेण उक्तं भाष्ये येन ज्योतिषा आत्मज्योतिषा आत्मचैतन्य ज्योतिषा मनः मतं भवति विज्ञातं भवति मनः अपि विज्ञातं भवति साक्षी चैतन्येन मनसि वृत्तयः सन्ति मनसि वृत्तयः उत्पन्नः भवति वृत्तिज्ञानम् अस्ति या वृत्तिः भवति अहं जानामि एषा वृत्तिः घटवृत्तिः पटवृत्तिः अतः मनः मतं भवति एव विज्ञातं भवति किन्तु ब्रह्म मनसा ब्रह्म ज्ञातुं शक्यते वा न अतः तद्ब्रह्म मनसा पुरुषः न जानाति तद्ब्रह्म चक्षुरिन्द्रिय द्वारा न पश्यति चक्षुषा न पश्यति येन येन चेतनात्मना चक्षुः चक्षुर्वृत्तिः पश्यति चक्षुंषि पश्यति तद्ब्रह्म तद्वत् श्रोत्रेन्द्रियेण शब्दं न गृह्णाति यत् श्रोत्रेण न शृणोति येन चैतन्यात्मज्योतिषा श्रोत्रं श्रुतं भवति न शृणोति येन श्रोत्रम् इदं श्रुतं भवति स्वकार्यक्षमं भवति तद्ब्रह्म यत् प्राणेन न प्राणिति तद्ब्रह्म प्राणेन न जीवति येन आत्मज्योतिषा प्राणः प्रणीयते अतः इंद्रियैः श्रोत्रादि इंद्रियैः मनसा ब्रह्म ज्ञातुं न शक्यते अतः एव उच्यते तदेव तद्ब्रह्म त्वम् असि किमर्थं तद्ब्रह्म किमर्थं ज्ञातुं न शक्यते इंद्रियैः मनसा तद्ब्रह्म त्वम् असि त्वमेव प्रेरकः इन्द्रियाणां मनसः अपि तद्ब्रह्म त्वम् इति महावाक्यम् तद्ब्रह्म इदं नेदं यदिदम् उपासते जनाः यम् उपाधि विशिष्टं ब्रह्म उपासते ध्यायन्ति ध्यानं कुर्वन्ति तद्ब्रह्म तत् न ब्रह्म इति तत् न ब्रह्म ब्रह्म न तु उपासना विषयः तत् न ब्रह्म इति पंचवारम् उच्यते अत्र पंचवारं चतुर्थ श्लोकात् आरभ्य अन्तिमश्लोकपर्यन्तं नेदं यदिदम् उपासते नेदं यदिदम् उपासते नेदं यदिदम् उपासते इति उच्यते स्वरूपत्वात् ब्रह्म उपासना विषयः न भवति तद्ब्रह्म त्वम् असि इति जगत्कारणं यत् ब्रह्म तत् त्वम् असि त्वमेव तत् इति उच्यते
द्वितीयखण्डः तत्र द्वितीयखण्डे किम् उक्तः इति चेत् ब्रह्मणः दुर्बोधत्वम् उच्यते। दुर्विज्ञेयत्वात् ब्रह्म सूक्ष्मत्वात् कथं ब्रह्मज्ञानं भवति, कथं ज्ञातुं शक्यते इति उच्यते दुर्बोधत्वम्। अत्र गुरुः वदति यत् ब्रह्म मया उक्तं तद् ब्रह्म ज्ञेयं नास्ति, ज्ञेयविषयः न। यः मन्यते अहं सम्यक् ब्रह्म जानामि सः न जानाति। यः मन्यते ब्रह्म अविज्ञातम् अस्ति मम, सः एव वेत्ति, सः एव तद्ब्रह्म वेत्ति। यदि मन्यसे सुवेदेति दब्रमेवापि नूनम् अथवा दहरमेवापि नूनम् त्वं वेत्थ ब्रह्मणो रूपम् यतस्य त्वं यतस्य देवेषु अतो मीमांसमेव ते अहं ब्रह्म सुष्ठु वेद्मि इति यदि त्वं मन्यसे तर्हि त्वं ब्रह्मणः रूपम् अल्पमेव वेत्सि, न अध्यात्मम् एव। अतः एव मीमांस्यं विचारणीयं कर्तव्यम् इति गुरुः वदति। तत् श्रुत्वा उत्तमशिष्यः वदति, किं वदति? नाहं मन्ये सुवेदेति नो न वेदेति वेद च, यो नस्तद्वेद तद्वेद नो न वेदेति वेद च इति। मया ब्रह्म विदितम् इति अहं मन्ये। मया ब्रह्म विदितम्, अहं सुष्ठु ब्रह्म जानामि इति नैव मन्ये। ब्रह्म न जानामि इति अपि अहं न मन्ये। मया ब्रह्म विदितम्। एतेन वाक्येन शिष्यः वदति अहं ब्रह्म जानामि, न तु विषयेन ब्रह्म न तु विषयः, स्वरूपत्वात्। अतः सुष्ठु जानामि इति न वदति। अतः एव शिष्येन उच्यते अहं सुष्ठु ब्रह्म जानामि इति नैव मन्ये, अहं ब्रह्म न जानामि इत्यपि न मन्ये, किन्तु मया विदितम्। किञ्च शिष्यः वदति यत् यो नस्तद्वेद तद्वेद नो न वेदेति वेद च। अस्माकं शिष्याणां मध्ये यः कश्चित् मम वचनं जानाति सः पुरुषः जानाति, ब्रह्म जानाति। यो नः इति अस्माकं शिष्याणां मध्ये यः मम वचनं जानाति, मम वचनस्य अवगमनं यस्य अस्ति सः पुरुषः ब्रह्म जानाति इति। शिष्यस्य वाक्यमपि उपनिषद् अनुवदति, यस्य मतं तस्य मतं, मतं यस्य न वेदतः इति। यस्य इति विदुषः, ज्ञानिनः। यस्य विदुषः ब्रह्म अमतं भवति, अविज्ञातं भवति, तस्य ज्ञानिनः विदुषः ब्रह्म मतं भवति, विज्ञातं भवति। यस्य अविदुषः ब्रह्म विज्ञातं भवति, तस्य ब्रह्म अविज्ञातं भवति। यस्य अविदुषः ब्रह्म विज्ञातं भवति, ज्ञातं भवति, तस्य अविज्ञातम् एव। अतः यस्य अमतम् अविज्ञातं, यस्य विदुषः अमतम् अविज्ञातं भवति, तस्य मतं भवति ब्रह्म इति उपनिषत् शिष्यस्य वाक्यम् अनुवदति भिन्नैः शब्दैः। अतः अत्र प्रश्नः उच्यते, प्रश्नः भवति कथम् अवेद्यस्य ब्रह्मणः भानं कथं भवति? यस्य अमतं तस्य मतम् इति उक्त्वा कथं ब्रह्म तु अति सूक्ष्मत्वात् दुर्विज्ञेयत्वात् ब्रह्मणः ज्ञानं कथं भवति, ब्रह्मणः भानं कथं भवति इति चेत् तदुक्तं
प्रतिबोध विदितं मतम् इति बोधं बोधं प्रति ब्रह्म विदितं भवति। यस्य सर्वे प्रत्ययाः विषयी भवन्ति सः आत्मा। सर्वे प्रत्ययाः विषयी भवन्ति यस्य सः आत्मा। प्रत्यये एव वृत्तिभिः एव आत्मा मनसि या वृत्तयः उत्पन्नः भवन्ति तैः एव आत्मा बुध्यते। अतः एव बोधं बोधं प्रति प्रतिबोधं विदितं मतम्। सर्वे प्रत्ययाः विषयी भवन्ति कस्य सः आत्मा इति। सः आत्मा तज्ज्ञानेन किं प्रयोजनम् आत्मज्ञानेन किं प्रयोजनं पुनः उच्यते। आत्मना विन्दते वीर्यं विद्यया विन्दते अमृतम् इति। आत्मज्ञानात् अमृतत्वम् अमरणधर्मत्वं विन्दते लभते। समाहित मनसा वीर्यं विन्दते। गुरु उपदिष्ट आत्मज्ञानेन अमृतम् अमृतत्वं विन्दते। अतः अमृतत्वम् अमरणधर्मत्वमेव धर्मज्ञानस्य प्रयोजनं। तद् ज्ञानम् अस्मिन् शरीरे एव ज्ञातव्यः। अत्र उच्यते इह चेदवेदीत् अत सत्यमस्ति न चेदिह वेदी महती विनष्टिः इति। अत्र अस्मिन् शरीरे एव आत्मज्ञानम् आत्मविद्या ब्रह्मविद्या आत्मज्ञान फलम् अत्र एव अस्मिन् शरीरे एव अस्मिन् जन्मनि एव ज्ञातव्यम्। अस्मिन् जन्मनि एव यः अस्मिन् शरीरे आत्मानं जानाति तस्य मोक्षफलं भवति। यदि आत्मसाक्षात्कारं न करोति अस्मिन् जन्मनि एव तस्य महती विनष्टिः। मनुष्य जन्म लब्ध्वा अपि यः आत्मा साक्षात्कारं न प्रयते आत्मसाक्षात्काराय न प्रयते तस्य जन्मनः किं प्रयोजनम्। अतः महती विनष्टिः एव। महती विनष्टिः इत्युक्ते जन्म मरणादि क्लेशः प्राप्तिः भवति तस्य विनाशः। तदेव विनाशः इति। महती विनष्टिः विनाशः संसारचक्रे वर्तते एव इति उच्यते। संसारचक्रे वर्तते महती विनष्टिः इति व्यतिरेकमुखेन उच्यते। आत्मज्ञानस्य प्रयोजनं मुक्तिः। आत्मसाक्षात्कारस्य प्रयोजनं मुक्तिः मोक्षः एव फलम्। यः न प्रयते आत्मसाक्षात्कारं प्राप्तये यः न प्रयते तस्य विनाशः एव भवति इति व्यतिरेकमुखेन उच्यते महती विनष्टिः इति। अतः यः भूतेषु चराचर प्राणेषु सर्वेषु स्थितम् एतत् प्रत्यक् ब्रह्म साक्षात् करोति सः एव अस्मात् लोकात् प्रेत्यास्मात् लोकात् अमृताः भवन्ति मुक्ताः भवन्ति इति पुनः एकवारम् आत्मविद्यायाः फलम् उपनिषदा उच्यते। द्वितीयखण्डस्य सारः। तृतीयखण्डे किं वर्तते? उपाख्यानं वर्तते, आख्यायिका वर्तते, यक्षोपाख्यानं। प्रथम अध्याये तथा द्वितीय अध्याये उक्तं ब्रह्म न इंद्रिय गोचरं न मनसा अपि ज्ञातुं शक्यते। अतः अविषयत्वात् न तु इंद्रिय गोचरम्। अतः एव उच्यते अविज्ञातं विजानातां विज्ञातम् अभिजानाताम् इति। इत्युक्ते अधिकारिणः सूक्ष्म बुद्धिः अपेक्ष्यते। मंदबुद्धिनां कथं ब्रह्मज्ञान संपादनं भवति। अतः एव
प्रथम अध्यायद्वयस्य अधिकारी तत्र धीरः सूक्ष्म बुद्धिमान् इति उपनिषदा सूचितं भवति। यदि शिष्यः यदि साधकः न सूक्ष्म बुद्धिमान् न धीरः किंतु स्थूल बुद्धिमान् तस्य अधिकारित्व अपेक्षा अस्ति इति चेत् तस्यापि शास्त्रं न निराकरोति। तस्यापि ज्ञान साधनम् उपदिश्य उपदेष्टुम् इष्ट्वा तदर्थमेव एषा आख्यायिका वर्तते। आख्यायिका रूपेण कर्मयोगः उपदिष्टः उपासना अपि उपदिष्टा भवति। कर्मयोगेन तथा उपासनया इति साधनैः अधिकारित्वं प्राप्य यत् उक्तं प्रथम अध्यायद्वये तद्ब्रह्म ज्ञातुं शक्यते। अतः तृतीयखण्डे एका आख्यायिका वर्तते। आख्यायिका द्वारा उपनिषत् किंचित् वदति। किं तत्? का आख्यायिका? ब्रह्मदेवानां अनुग्रहार्थम् अनुग्रह असुराणां जयः तदेव अनुकूलः। अतः देवानां कृते संग्रामे ब्रह्म जितवत्। संग्रामे युद्धे देवाः विजयं प्राप्तवन्तः। तेन किम् अभवत्? तेषां ते पूजिताः अभवन्। ब्रह्म विना युद्धे असुराणां पराजयः न संभवति। किन्तु एतद् विषयम् अज्ञात्वा देवाः चिन्तितवन्तः अस्माकम् एव जयः, अयं जयः, अस्माकम् एव अयं महिमा। ऐक्षन्त अस्माकमेव अयं जयः, अस्माकमेव जयः महिमा इति स्वश्लाघनं कृतवन्तः अभिमानिनः भवन्ति। अतः तेषाम् अहङ्कारं नाशयितुं ब्रह्म यक्षरूपेण प्रादुर्भूतं भूत्वा देवानां मध्ये यक्षरूपेण प्रादुर्भूतवत् ब्रह्म। तद्ब्रह्म किम् इति देवाः न ज्ञातवन्तः। अतः सः यक्षः कः इति ज्ञातुम् इच्छया देवाः अग्निम् उक्तवन्तः, त्वं गत्वा कः सः यक्षः इति ज्ञात्वा सः कः यक्षः, सः प्रकाशः वर्तते, कः सः इति ज्ञात्वा आगच्छतु इति देवाः प्रेषितवन्तः। अग्निः अपि यक्षं प्रति गतवान्। यदा अग्निः यक्षस्य समीपं गतवान् तदा एव यक्षः पृष्टवान्, त्वं कः इति। सर्वैः अग्निः ज्ञायते एव, किन्तु यक्षः पृच्छति, दृष्टवान् कः त्वम् इति। अतः यक्षस्य प्रश्नं श्रुत्वा अग्निः लज्जितः अभवत्। कथं सः मां न जानामि इति चिन्तितवान्। अग्निः उक्तवान्, अहम् अग्निः नाम्ना अहं लोके प्रसिद्धः अस्मि। मम अन्य नाम अपि अस्ति, जातवेदाः इति सर्वम् उक्तवान्। अग्नेः उत्तरं श्रुत्वा यक्षः पुनः पृष्टवान्, तव वीर्यं किं? वदतु, तव सामर्थ्यं किम्? अग्निना उक्तम्, अहं सर्वं दहेयं, सर्वं भस्मीकरोमि। एतत् श्रुत्वा अग्नेः समीपे एकं
शुष्कं तृणं स्थापितवान् यक्षः स्थापयित्वा उक्तवान् मया स्थापितम् एतत् तृणं त्वं भस्मीकुरु किन्तु अग्निना कर्तुं न शक्यते असमर्थः अभवत् अग्निः अतः लज्जितः भूत्वा किं कृतवान् अग्निः प्रत्यागतवान् देवान् प्रति प्रत्यागतवान् अहं मया सः इति ज्ञातुं शक्यते इति अनन्तरं देवाः वायुं प्रेषितवान् वायुः अपि तद्वत् तत्र गत्वा त्वं कः इति पृष्ट्वा तदनन्तरमेव यक्षेण पृष्टः त्वं कः इति सः एव एतावत् लज्जितः भूत्वा प्रत्यागतवान् यक्षः वायोः समीपे अपि एकं तृणं स्थापयित्वा चालयतु इति पृष्टवान् किन्तु वायुना चालयितुं न शक्यते अतः सः एव लज्जितः भूत्वा देवान् प्रत्यागतवान् अन्ते किं कः गतवान् इन्द्रः गतवान् यक्षं प्रति इन्द्रः गतवान् यदा इन्द्रः गतवान् तदा यक्षः अन्तर्हितः अभवत् तिरोभूतः अभवत् तस्य स्थाने उमावती ऐमवती पार्वती प्रादुर्भूता यक्षस्य स्थाने तद्दृष्ट्वा सा एव सा ऐमवती पार्वती इत्युक्ते विद्या एव विद्यास्वरूपी सा प्रादुर्भूता इन्द्रः विनयेन माम् उपदिशतु इति ब्रह्मोपदेशं प्रार्थितवान् इति कल्पनीयं ब्रह्मोपदेशं प्रार्थितवान् सा अपि उपदिष्टवती तेन इन्द्रः ज्ञानं लब्धवान् इन्द्रेण सर्वाः देवाः अपि ज्ञानं लब्धवन्तः ज्ञानेन आत्मज्ञानेन ते सर्वे महिमां प्राप्तवन्तः तदेव आख्यायिका चतुर्थखण्डे अपि आख्यायिका वर्तते एव आख्यायिका चतुर्थखण्डे आख्यायिका सम्पूर्णा भवति यथा इन्द्रेण पृष्टः उमादेवी इन्द्रं बोधयति यत् सः यक्षः साक्षात् ब्रह्म एव इति युष्माकं जयः वस्तुतः ब्रह्मणः एव न तु युष्माकम् इति ब्रह्मोपदेशम् उपदिष्टवती उमादेवी ब्रह्मविद्यां प्राप्य इन्द्रादिदेवताः यशः प्राप्तवन्तः अनन्तरम् अस्मिन् खण्डे उपासनाः उपदिष्टाः उपनिषदः उपासनाः उपदिष्टाः सन्ति अधिदैव उपासना अध्यात्म उपासना तथा गुणविशिष्ट ब्रह्मोपासना द्वे अधिदैव उपासना तु द्वे अधिदैव उपासने उपदिष्टे तथा अध्यात्म उपासना अपि गुणविशिष्ट ब्रह्मोपासना अपि उपदिष्टा उपासनया किं फलम् उपासनया चित्तनैश्चल्यं भवति अधिकारित्वं प्राप्नोति साधकः अतः एव उपासनायाः उपदेशः कृतः अतः कं प्रति अधिकारिणं प्रति मंद शिष्यान् प्रति अधिकारित्व प्राप्तये एव मंद अधिकारिणं प्रति उपासनाः उपदिष्टाः अत्र एव वर्तते एषः मन्त्रः सर्वान् उपदेशान् श्रुत्वा शिष्यः पुनः पृच्छति उपनिषदं भो ब्रूहि इति उपनिषदं भो ब्रूहि मया उपनिषदम् मया उपनिषद् उक्ता एव प्रथम अध्याये द्वितीय अध्याये एव उक्ता एव उपनिषद् उक्ता एव संपूर्णा एव पुनः शिष्यः पृच्छति उपनिषद् भो ब्रूहि तत् श्रुत्वा आचार्य उक्तवान् ते उपनिषद् उक्ता आत्मज्ञानम् उक्तमेव श्रोत्रस्य श्रोत्रम् इत्यादि मंत्रैः उपनिषत् कथिता एव
अतः शिष्यस्य प्रश्नं श्रुत्वा अत्र आचार्यः अनन्तरं ब्रह्मविद्याप्राप्तये अंतःकरणशुद्धिः आवश्यकी इति कृत्वा अंतःकरणशुद्ध्यर्थं कानिचित् साधनानि आचार्यः अत्र उक्तवान्। साधनानि साधनं कर्मयोगः उपासना इति। तदर्थमेव उपासना अपि उक्ता एव पूर्वम्। उपासनया निश्चित नैश्चल्यं भवति, कर्मयोगेन अंतःकरणशुद्धिः भवति। अतः अंतःकरणशुद्ध्यर्थं योग्यताप्राप्त्यर्थं साधनानि कर्मयोगरूपेण उपासना रूपेण आचार्यः उक्तवान्। अनन्तरम् एव किञ्चित् अन्य साधनानि अपि उक्तवान्। तपः तस्य इति तस्याः ब्रह्मविद्यायाः अपेक्षिता का अपेक्षिता ब्रह्मविद्या प्राप्तये प्राप्तये योग्यता अपेक्षिता। तदर्थमेव उक्तः तपः दमः कर्म सत्यम इत्यादि साधनानि। तपः इत्युक्ते स्वधर्म आचरणं। तपः स्वधर्म निष्ठा एव तपः। दमः इत्युक्ते इन्द्रिय सर्वेन्द्रियाणां निग्रहः दमः शमः विवेक इति दमः इति पदेन शमः अपि शमः दमः तितिक्षा श्रद्धा सर्वे गृह्यन्ते एव। कर्म इत्युक्ते निष्कामकर्म, शास्त्रविहितं श्रौतकर्म स्मार्तकर्म या लौकिक कर्म यत् कर्म विहितं तत्सर्वं निष्कामरूपेण कर्मयोग बुद्ध्या कर्तव्यम्। अतः कर्म सत्यम् इति सत्यवचनं सत्यवचनस्य परिपालनं यथार्थभाषणं तथा भाषणस्य यत् उक्तं तत् तस्य परिपालनमेव तद्वत् आचरणं करणीयं सत्यम् इति कानिचित् साधनानि ब्रह्मविद्यायाः साधनानि भवन्ति। अतः आचार्येण अन्ते शिष्यान् प्रति उक्त्वा पुनः अन्ते उच्यते ब्रह्मविद्यां प्राप्य अस्मात् संसारात् यो वा एताम् एवं वेद एतां ब्रह्मविद्यां वेद पाप्मानम् अपहत्य अन्ते स्वर्गे लोके स्वर्गलोकः इति युक्ते स्वर्गलोकः इति युक्ते न तु आपेक्षिक स्वर्गलोकः आत्यन्तिक स्वर्गलोकः तत्तु अत्र एव भवति, इह एव भवति, इह जन्मनि एव भवति, आत्मज्ञानेन एव भवति। तदेव स्वर्गलोकः। स्वर्गलोके ज्येये सः स्वर्गलोके ज्येये इति सः जायसी तत्र एव प्रतिष्ठति भवति। प्रतिष्ठति इति अन्ते द्विवारम् उक्त्वा उपनिषदः समाप्तिः सूच्यते। भाष्यकारेण उक्तम् पाप्मानम् अपहत्य यः एताम् इति ब्रह्मविद्यां कामिम् उपनिषदं यः जानाति सः स्वर्गलोके निर्दुःखात्मनि परे ब्रह्मणि इत्यर्थः। स्वर्गलोके इति न तु ब्रह्मलोकः न तु स्वर्गलोकः, ब्रह्म एव लोकः, सः एव तत्र दुःखं नास्ति, तत्र आत्मनि दुःखं नास्ति, ब्रह्मणि दुःखं नास्ति। अतः निर्दुःखात्मनि परे ब्रह्मणि ज्येये इति महती सर्वमहत्तरे प्रतिष्ठति। तद्ब्रह्म आत्मत्वेन अवगम्य ब्रह्म प्रतिष्ठति प्रतिपद्यते। ब्रह्म
भूत्वा ब्रह्मज्ञानं ब्रह्मैव भवति, ब्रह्म ज्ञात्वा ब्रह्मैव भवति इत्यर्थः। प्रतिष्ठति प्रतिष्ठति ब्रह्म प्रतिपद्यते, ब्रह्म लभते, ब्रह्म लाभः न तो विषय लाभः। यथा अन्य विषय लाभः भवति तद्वत् न, ब्रह्म लाभः तु आत्मलाभः, आत्मलाभः एव ब्रह्म लाभः। कर्मणा न तस्य लाभः न भवति, आत्मलाभः। अतः एव उक्तं वेत् तत् न तो अप्राप्तस्य प्राप्तिः, प्राप्तस्य प्राप्तिः, वित्तस्य वित्तिः इति। अतः एव यत् आत्मत्वेन अवगम्य तद्ब्रह्म अहम् अस्मि इति अवगम्य किं भवति, ब्रह्म भूत्वा ब्रह्मैव भवति, ब्रह्म प्रतिपद्यते इति उपनिषत् समाप्ता भवति। अन्ते पुनः एकवारं शान्तिपाठः भवति इति उपनिषत् समाप्ता। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः। ಧನ್ಯವಾದಗಳು. ಧನ್ಯವಾದ. We will do दक्षिणामूर्ति स्तोत्रम